अथ त्रिंशः सर्गः हनुमानपि विश्रान्तः सर्वं शुश्रावतत्वतः सीतायास्त्रिजटायाश्च राक्षसीनां च तर्जनम् हनुमानपि विश्रान्तः सर्वं शुश्रावतत्वतः सीतायास्त्रिजटायाश्च राक्षसीनां च तर्जनम् अवेक्षमाणस्तां देवीं देवतामिव नन्दने ततो बहुविधां चिन्तां चिन्तयामासवानरः यां कपीनां सहस्राणि सुबहून्ययुतानि च दिक्षु सर्वासु मार्गन्ते ते सेयमासादिता मया चारेण तु सुयुक्तेन शत्रोः शक्तिमवेक्षतां गूढेन चरता तावदवेक्षितमिदं मया राक्षसानां विशेषश्च पुरी चेयमवेक्षितां राक्षसाधिपतेरस्य प्रभावो रावणस्य च युक्तं तस्या प्रमेयस्य सर्वसत्त्वदयावतः समाश्वासयितुं भार्यां पतिदर्शनकाङ्क्षिणीम् अहमाश्वासयाम्येनां पूर्णचन्द्रनिभाननाम् अदृष्टदुःखां दुःखार्तां दुःखस्यान्तमगच्छतीं यदि ह्यहमिमां देवीं शोकोपहतचेतनाम् अनाश्वास्य गमिष्यामि दोषवद्गमनं भवेत् गतेहि तत्रेयं राजपुत्री यशस्विनी परित्राणमविन्दन्ती जानकी जीवितं त्यजेत् मया च स महाबाहुः समाश्वासयितुं न्याय्यः सीतादर्शनलालसः निशाचरीणां प्रत्यक्षमनर्हं चापि भाषणं कथं नु खलु कर्तव्यमिदं कृत्र ह्यहम् अनेन रात्रिशेषेण यदि नाश्वास्यते मया सर्वथा नास्ति सन्देहः परित्यक्ष्यति जीवितम् रामश्च यदि पृच्छेन्मां किं मां सीताब्रवीद्वचः किमहं तं प्रतिब्रूयाम सम्भाष्य सुमध्यमां सन्देशरहितं मामितस्त्वरया गतं निर्दहेदपि काकुत्स्थः कृद्धस्तीव्रेण चक्षुषा इति चोद्योजयिष्यामि भर्तारं रामकारणात् व्यर्थमागमनं तस्य ससैन्यस्य भविष्यति अन्तरं त्वहमासाद्य राक्षसीनामिह स्थितः शनैराश्वासयिष्यामि सन्तापबहुलामि माम् अहं त्वतितनुश्चैव वानरश्च विशेषतः वाचं चोदाहरिष्यामि मानुषीमिह संस्कृतां यदि वाचं प्रदास्यामि द्विजातिरिव संस्कृतां रावणं मन्यमाना मां सीता भविष्यति वानरस्य विशेषेण कथं स्यादभिभाषणम् अवश्यमेव वक्तव्यं मानुषं वाक्यमर्थवत् मया सान्त्वयितुं शक्या नान्यथेयमनिन्दिता